भ्रमः द्राघीयान्नीलकेशी च जाग्रदम्बुजलोचनः घृणावान् घृणिसम्मोहो महाकालाग्निदीधितिः ज्वालाकरालवदनो महोल्काकुलवीक्षणः सदा निर्भिन्नमेघौघो दंष्ट्राध्रुव्यात्तदिक्कटः उच्छ्वासाकृष्टभूतेषु निःश्वासस्त्यक्तविश्वसृट् अन्तर्भ्रमज्जगद्गर्भो अनन्तो ब्रह्मकपालहृत् उग्रो वीरो महाविष्णुर्ज्वलनः सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्युभृत्यः सनातनः सभास्तम्भोद्भवो भीमः शिरोमाली महेश्वरः द्वादशादित्यचूडालः कल्पधूमसटाच्छविः हिरण्यकोरश्चलभिन्ननखः सिंहमुखो नखः प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्यः सिद्धः साध्यप्रपूजितः लक्ष्मीनृसिंहो देवेशो ज्वालाजिह्वाम् कमालिकः खट्टी खेटी महेश्वासी कपाली मुसलीहली आशीशूली महाबाहुर्ध्वरघ्नो रोगलुण्ठकः मौञ्जीयुच्छात्रकोदण्डी कृष्णाजिनधरो वटुः अधीतवेदो वेदान्तोद्धारको ब्रह्मनैष्टिकः अहीरशयनप्रीत आदितेयो नघो हरिः संवित्प्रियः सामवेद्यो बलिवेष्मप्रतिष्ठितः बलिक्षालितपादाब्जो विन्ध्यावलिविमानितः त्रिपादभूमिस्वीकर्ता विश्वरूपप्रदर्शकः धृतस्त्रिविक्रमस्वाङ्घ्रिणकभिन्नाण्डकर्परः पश्चातवाहिनीधारा पवित्रितजगत्त्रयः विधिसम्मानितः पुण्यो दैत्ययोद्धाजयोर्जितः सुरराज्यप्रदः शुक्रमदहृत्सुगतीश्वरः यामजज्ञः कुठारी च वार्तवीर्यविदारणः रेणुकायाः शिरोहारी दुष्टक्षत्रियमर्दनः वर्चस्वीदानशीलश्च धनुष्मान् ब्रह्मवित्तमः अत्युदग्रः समग्रश्च न्यक्रोधो दुष्टनिग्रहः रविवंशसमुद्भूतो राघवो भरताग्रजः कौसल्यातनयो रामो विश्वामित्रप्रियङ्करः राटकालिः सुबाहुघ्नो बलातिबलमन्त्रवान् अहल्याशापविच्छेदी प्रविष्टजनकालयः स्वयंवरसभासंस्थैषचापप्रभञ्जनः जानकीपरिणेता च जनकाधीशसंस्तुतः जमदग्नितनूजातयोद्धायोऽध्यादिपाग्रणीः पितृवाक्यप्रतीपानत्यक्तराज्यः स लक्ष्मणः सतीतश्चित्रकूटस्थो भरताहितराज्यकः काकदर्पप्रहर्ता च दण्डकारण्यवासकः पञ्चवट्याम् विहारी च स्वधर्मपरिपोषकः विराधः अगस्त्य मुख्यमुनिसम्मानितः पुमान् कपिसंवृतः